पनसावकुलालोध्राः कर्णिकाराश्च शिंशपाः पनसावकुलालोध्राः कर्णिकाराश्च शिंशपाः देवदारुकाञ्चनारा आम्राश्चैव सुमेरवः देवदारुकाञ्चनारा आम्राश्चैव सुमेरवः लिकुचा हिङ्गुलाश्चैला लवङ्गाः कट्फलास्तथा लिकुचा हिङ्गुलाश्चैला लवङ्गाः कट्फलास्तथा पाटला मुचुकुन्दाश्च फलिन्यो जघने फलाः पाटला मुचुकुन्दाश्च फलिन्यो जघने फलाः तालास्तमालाः सालाश्च कङ्कोला नागभद्रकाः तालास्तमालाः सालाश्च कङ्कोला नागभद्रकाः पुन्नागाः पीलवः साल्वका वै कर्पूरशाखिनः पुन्नागाः पीलवः साल्वका वै कर्पूरशाखिनः अश्वकर्णा हस्तिकर्णास्तालपर्णाश्च दाडिमाः अश्वकर्णा हस्तिकर्णास्तालपर्णाश्च दाडिमाः गणिका बन्धुजीवाश्च जम्बीराश्च कुरण्डकाः गणिका बन्धुजीवाश्च जम्बीराश्च कुरण्डकाः चाम्पेया बन्धुजीवाश्च तथा वै कनकद्रुमाः चाम्पेया बन्धुजीवाश्च तथा वै कनकद्रुमाः काला गुरुद्रुमाश्चैव तथा चन्दनपादपाः काला गुरुद्रुमाश्चैव तथा चन्दनपादपाः